श्री विष्णुस्तुति वराह उवाच नमोस्तु विष्णवे नित्यं नमस्ते पीतवाससे नमस्ते चाद्य रूपाय नमस्ते जल रूपिणे नमस्ते सर्वसंस्थाय नमस्ते जलशायिने नमस्ते क्षितिरूपाय नमस्ते तेजसात्मने नमस्ते वायुरूपाय नमस्ते व्योमरूपिणे त्वं देवः सर्वभूतानां प्रभुस्त्वमसि निश्चयः त्वमोंकारो वशकारः सर्वत्रैव च संस्थितः त्वमादिः सर्वदेवानां तव चादिर्न विद्यते त्वं भूस्त्वं च भूवो देव त्वं जनस्त्वं महस्मृतः त्वं तपस्त्वं च सत्यं च त्वयि देव चराचरं त्वत्तो भूतमिदं विश्वं त्वदुद्भूतारुगादयः त्वत्तः शास्त्राणि जातानि त्वत्तो यज्ञः प्रतिष्ठितः त्वत्तो वृक्षाविरुधश्च त्वत्तः सर्वावनौषधिः पशवः पक्षिणः सर्पास्त्वत्त एव जनार्दन ममापि देवदेवेश राजा दुर्जय संज्ञितः अगातोभ्यागतस्तस्य अतिथ्यं कर्तुमुत्सहे तस्य मे निर्धनस्याद्य देवदेव जगत्पते भक्ति नम्रस्य देवेश कुरुष्वान्नद्य संचयम् यं यं स्पृशामि हस्तेन यं यं पश्यामि चक्षुषा वृक्षं वा तृणकन्दं वा तत्तदनं चतुर्विधं तथा त्वन्यतं वापि युद्धातं मनसा मया तत्सर्वं सिद्ध्यतां मह्य नमस्ते परमेश्वर इति स्तुत्या तु देवेश स्तुतोष जगतां पतिः मनेस्तस्य स्वकं रूपं दर्शयामास केशवः।